पितृपक्षात् अवश्य करा पितृस्तोत्र अर्चितानां मूर्तानां पितॄणां दीर्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्ष मारीचयोस्तथा सप्तर्ष्यां तथान्येषां तान् नमस्यामि कामदाम् मन्वनिनां मुनीत्राणां सूर्याचन्द्रमसोस्तथा तान्नमस्याम्यहं सर्वान् पितृनक्षु दधावपि नक्षत्राणां गृहाणां च वायवग्नेर्नवस्तथा द्यवापृथियोश्च तथा नमस्यामि कृतञ्जलि देवर्षिणां जनिषुश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातृं नमस्येऽहं कृताञ्जलि प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलि नमनवगणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयं भुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधरान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् नमस्यामि पितृनः अग्निशोषमयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तया जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणा तेभ्यो अखिलेभ्य योगिभ्यः पितृभ्य यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजा